ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 14 श्लोक 4। स्तुवते पुलक स्तुवते पुलक आवृताय तस्मै आवृताय तस्मै स्तुवते पुलक आवृताय तस्मै स्तुवते पुलक आवृताय तस्मै स्तुवते पुलकावृताय तस्मै स्तुवते पुलकावृताय तस्मै मनुपुत्रीं मनुपुत्रीं दयितां दयितां नवापि पुत्रीः नवापि पुत्रीः मनुपुत्रीं दयितां नवापि पुत्रीः मनुपुत्रीं दयितां नवापि पुत्रीः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः कपिलं च सुतं स्वम् एव पश्चात् स्वम् एव पश्चात् स्वमेव पश्चात् स्वमेव पश्चात् कपिलं च सुतं स्वमेव पश्चात् कपिलं च सुतं स्वमेव पश्चात् स्वगतिं च अपि अनुगृह्य स्वगतिं च अपि अनुगृह्य स्वगतिं च अपि अनुगृह्य स्वगतिं चाप्यनुगृह्य स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्वगतिं चाप्यनुगृह्य निर्गतो भूः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः।